नैवेद्यं निवेदयामि ओम नाभ्यायाशेदं दर्घगों फिर फ्लोर्योः समवर्ततापद्भ्यां भोमृतिसहस्रोद्रा तथा लोकान् अकल्पयान्ना नानाविधानि नैवेद्यादि निवेदयामि निवेद्यान्ते आचमनीयं जलं समर्पयामि आचमनीयं पुनराचमनीयं मध्ये पानीयम् उत्तरापोषणं समर्पयामि मुखवासार्थे सफलताम्बूलम् एलालोङ्गादिकं समर्पयामि गणितायाः पूजायाः साधुगुण्यार्थे द्रव्यदक्षिणां समर्पयामि ओम हिरण्यगर्भः समवर्तताग्रे भूतशजातः पतिरेकयाशेत शताधार पृथिवीं द्यामुते मां कस्मै देवाय हविगां कृतायाः पूजायाः साधुगुण्यार्थे द्रव्यदक्षिणां समर्पयामि प्रार्थयेत खड्गं चक्रगदेषु चापपरिघाम् चोलम्बुसोण्डीं शिरा शङ्खां शान्दधतीं करस्त्रिनयनां सर्वाङ्गभूषावृतां नीलास्मद्युतिमस्य पाददशकां सेवे महाकालिकां कालिकां यामस्तौत्सपिते हरौ कमलजो हन्तं मधुं कैटभम् अक्षास्राक्परसों गदे सुकुलिशां पद्मं धनुष्कुण्डिकां दण्डां शक्तिमसीं च चर्मजलजां घण्टां सुराभाजनां शूलां पाशसुदर्शने च दधते हस्ते प्रसाम्नाननां सेवे लक्ष्मीं सरोजस्थितां घंटा सोलहलानि शंखमुसले चक्रं धनो सायकां हस्ताब्जैर्दधतीं घनां दविलसा चेतां सुतोल्यप्रभां गौरी देहसमुद्भवां त्रिजगताम् आधारभूतां महापूर्वामत्र सरस्वती मनुभजे शुम्भादिदेत्यार्दिने प्रार्थना पूर्वक अनंत कोटि नमस्कारान् समर्पयामि भूर्भुवः स्वः महाकाली महालक्ष्मी महासरस्वती देवता सहित गजाननादि चतुष्षष्ट्योगनेभ्यो नमः हस्ते जलं गृहीत्वा अनेन कृतार्चनेन पूजनेन गजाननादि चतुष्षष्ट्योगिन्यः प्रियन्तां नमः। बोल साचे दरबार की जय। ततः क्षेत्रपाल पूजनम् हस्ते पुष्पानि गृहीत्वा ध्यानम् ॐ मनःस्वसमविदन्यन्यमस्माद् वैश्वानरात् पुर एतारमग्नेः एमेनमवृधन्नमृता अमर्त्यं वैश्वानरम् चैत्रजित्याय देवाः ध्यायामि ध्यानार्थे पुष्पाणि समर्पयामि भूर्भुवस्वः अजरादि एकोनपञ्चाक्षत्रपालमण्डलस्थ देवताभ्यो नमः समर्चनं कुर्यात् ॐ मनो ज्योतिर्युगधामाज्यस्य बृहद्भद्रयज्ञमिमं तनोद्वरिष्ठं यज्ञगोन्फमिमं दधातु विश्वे देवा शय्यमादयन्तामो प्रतिष्ठार्थे एतानक्षतान् समर्पयामि समर्चन